ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अथ त्रयोदशोऽध्यायः। श्रीभगवानुवाच सत्वं रजस्तम इति गुणा बुद्धिर्न चात्मनः। सत्त्वेनान्या तमौहन्या सत्वं सत्त्वेन चैव हि। सत्त्वात् धर्मो भवेद् वृद्धाद् पुंसो मद्भक्तिलक्षणः। सात्विकोपासया सत्वं ततो धर्मः प्रवर्तते। धर्मो रजस्तमो हन्या सत्त्ववृद्धिरनुत्तमः। आसु नश्यति तन्मूलो ह्यधर्मा उभये हते। आगमोपः प्रजादेशः कालः कर्म च जन्म च। ध्यानं मंत्रोऽथ संस्कारो दशैते गुणहेतवः। तत्तत्सात्विकमेवैषां यद् यद् वृद्धा प्रचक्षते। निन्दन्ति तामसं तत्तद् राजसं तदुपेक्षितम्। सात्विकान्येव सेवेता पुमान् सत्त्वविविद्धये। ततो धर्मस्ततो ज्ञानं यावस्मृतिरपोहनम्। वेणुसंघर्षजो वह्निर्दग्ध्वा शाम्यति तद्वनम्। एवं गुणव्यत्ययजो देहः शाम्यति तत्क्रियः। उद्धव उवाच विदन्ति मर्त्याः प्रायेण विषयान् पदमापदाम्। तथापि भुञ्जते कृष्णा तत्कथं स्वखराजवत्। श्रीभगवानुवाच अहमित्यन्यथा बुद्धि प्रमत्तस्य यथा हृदि। उत्सर्पतिरजो घोरं ततो वैकारिकं मनः। रजो युक्तस्य मनसः संकल्पः सविकल्पकः। ततः कामो गुणध्यानात् दुस्सह स्याद्धि दुर्मते। करोति कामवशगः कर्माण्या विजितेन्द्रियः। दुःखोदर्काणि सम्पश्यन् रजो वेगविमोहितः। रजस्तमोभ्यां यदपि विद्वान् विक्षिप्तधीः पुनः। अतन्द्रितो मनो युञ्जन् दोषदृष्टिर्न सज्जते। अप्रमत्तो नु युञ्जीता मनो मय्यर्पयन् शनैः।
अनिर्विण्णो यथा कालं जितश्वासो जितासनः एतावान् योग आदिष्टमच्छिष्यैः सनकादिभिः सर्वतो मन आकृष्यामय्यद्धावेश्यते यथा उद्धव उवाच यदा त्वं सनकादिभ्यो येन रूपेण केशव योगमादिष्टवानेतरूपमिच्छामि वेदितो श्रीभगवानुवाच पुत्रा हिरण्यगर्भस्य मानसा सनकादयः पप्रच्छु पितरं सूक्ष्मां योगस्यैकान्तिकीं गते सनकादय ऊचुः गुणेष्वाविशते चेतो गुणाश्चेतसि च प्रभो कथमन्योन्यसन्त्यागो मुमुक्षोरतितितीर्षो श्रीभगवानुवाच एवं पृष्टो महादेवः स्वयंभूर्भूतभावनः ध्यायमाना प्रश्नबीजं नाभ्यपद्यत कर्मधि सा मां चिन्तयद्देवा प्रश्नपारतितीर्षया तस्याहमहंसरूपेण सकाशमगमं तदा दृष्ट्वा मां ता उपव्रज्य कृत्वा पादाभिवन्दना ब्रह्माणमग्रतः कृत्वा पप्रच्छु को भवानिति इत्यह मुनिभिः पृष्टस्तत्त्वजिज्ञासुभिस्तदा यदवोचमहं तेभ्यः तदुद्धव निबोध मे वस्तुनो यद्य नानात्वामात्मनः प्रश्न ईदृशः कथं घटेत वो विप्रा वक्तुर्वामेक आश्रयः पंचात्मकेषु भूतेषु समानेषु च वस्तुतः को भवानिति वह प्रश्नो वाचारम्भो यनर्थकः मनसा वचसा दृग्भ्या गृह्यतेऽन्यैरपीन्द्रियैः अहमेव न मत्तोऽन्यादिति बुद्ध्यध्वमञ्जसा गुणेष्वाविशते चेतो गुणाश्चेतसि च प्रजा जीवस्य देह उभयं गुणाश्चेतो मदात्मनः गुणेषु च विसच्चित्तमभीक्ष्णं गुणसेवया
गुणाश्च चित्तप्रभवा मद्रूपा उभयं त्यजेत् जाग्रस्वप्ना सुसुप्तं च गुणतो बुद्धिवृत्तयः तासां विलक्षणो जीवः साक्षित्वेन विनिश्चितः यर्हि संसृतिबन्धो यामात्मनो गुणवृत्तिदः मयि तुर्ये स्थितो जय्या त्यागस्तद्गुणचेतसा अहंकारः कृतं बन्धामात्मनोऽर्था विपर्यया विद्वान् निर्विद्य संसारा चिन्तां तुर्ये स्थितस्त्यजेत् यावन्नानार्थधीः पुंसो न निवर्तेत युक्तिभिः जागर्त्यपि स्वपन्नज्ञा स्वप्ने जागरणं यथा असत्वादात्मनोऽन्येषां भावानां तत्कृताभिधा गतयो हेतवश्चास्यामृषा स्वप्नदृशो यथा यो जागरे बहिरनुक्षणधर्मिणोऽर्थान् भुङ्क्ते समस्तकरणैर्हृदि सदृक्षान् स्वप्ने सुसुप्त उपसंहरते स एका स्मृत्यन्वया त्रिगुणवृत्तिदिगेन्द्र द्रियेशः एवं विमृश्य गुणतो मनसत्यवस्था मनमायया मयि कृता इति निश्चितार्था संच्छेद्य हार्दमनुमानसदुक्तितीक्ष्णा ज्ञानासिना भजत माखिल संशयाधे ईक्षेत विभ्रममिदं मनसो विलासं दृष्टा विनष्टमतिलोलमलातचक्रम् विज्ञानमेकमुरुधेव विभाति माया स्वप्नस्त्रिधा गुणविसर्गकृतो विकल्पः दृष्टिं तथा प्रतिनिवर्त्य निवृत्ततृष्णास्तुष्टिं भवेन्निजसुखानुभवो निरीहः सन्दृश्यते क्वच यदिदमवस्तु बुद्ध्या त्यक्ता भ्रमाय न भवे स्मृतिरानिपातात्।
उत्थितं वा सिद्धो न पश्यति यतोऽध्यगमस्वरूपम् दैवादपेतमुत दैववसादुपेतं वासो यथा परिकृतं मदिरामदान्धम् देहोऽपि दैववसगः खलु कर्म यावस्वारम्भकं प्रतिसमीक्षत एव सासुः प्रपञ्चमधिरूढसमाधियोगा स्वाप्नां पुनर्न भजति प्रतिबुद्धवस्तुः मयैतदुक्तं वो विप्रा गुह्यं यत् सांख्ययोगयोः जानीतमागतं यज्ञं युष्मद्धर्मविवक्षया अहं योगस्य सांख्यस्य सत्यस्य अर्थस्य तेजसः परायणं द्विजश्रेष्ठा श्रियः कीर्तिर्दमस्य च मां भजन्ति गुणाः सर्वे निर्गुणं निरपेक्षकाः सुहृदं प्रियमात्मानं साम्यासङ्गादयो गुणाः इति मे छिन्न संदेहा मुनयः सनकादयः सभाजयित्वा परया भक्त्या गृणत संस्तवैः तैरहं पूजितः सम्यक् संस्तुतः परमर्षिभिः प्रत्ययाय स्वकं धाम पश्यतः परमेष्ठिनः स्वस्ति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे त्रयोदशोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। बोलिए भागवत भगवान की जय।